ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। जङ्गारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरणमिदं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवरं जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलादिनाथम्। अथ श्रीमद्भागवत महापुराणं चतुर्थस्कन्ध द्वादशोऽध्यायः। ध्रुवंकु कुबेरंक वरदान ओ ध्रुवंकर विष्णुलोक प्राप्ति। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरुर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिवृद्ध्य वैशसात् अपेदमन्यं भगवान् धनेश्वरः तत्रागतश्चारणजक्षकिन्नरैः संस्तूयमानो अभ्यवत् कृताञ्जलिं। धनद उवाच भो भो क्षत्रियदायाद परितुष्टोऽस्मि तेन जस्तुं पितामहादेशात् वैरं दृष्ट्य जमत्यज। न भवानवधिजग्मान् न जसा भ्रातरं तव काल एव हि भूतानां प्रभुरप्ययभावयोः। अहं त्वमित्यपार्थ धीरा ज्ञानात् पुरुषस्य हि स्वाप्निवा भात्य तद्ध्यानात् जयाबन्ध विपर्ययो। तद्गच्छ ध्रुवभद्रं ते भगवन्तं मधोक्षजं सर्वभूतात्मभावेन सर्वभूतात्मविग्रह। भजस्व भजनीयाङ्घ्रिम् अभवाय भवच्चिदं युक्तं विरहितं शक्त्या गुणमयात्ममायया। वृणीहि कामं नृपजन्मो न गतं मत्तस्तद्मोत्तानपदे विशङ्कितः। वरं वरार्हों भुजनावपादयो रनन्तरं त्वां वयमङ्गशुश्रुवम्। मैत्रेय उवाच स राजराजेन वराय चोदितो ध्रुवो महाभागवतो महामति
हरौ स बभ्रे चलितां श्रुते जया तरत्यजत्रेण दुरत्ययं तमः तस्य प्रीतेन मनसा तां दत्तैडबिडस्ततः पश्चातोऽन्तर्दशेषोऽपि स्वपुरं प्रत्यपद्यत अथा जजत यज्ञेशं क्रतुभिर्भुरि दक्षिणैः द्रव्यक्रियादेवतानां कर्मफलप्रदम् सर्वात्मन्युच्युते सर्वे तीव्रोघां भक्तिमुद्वहन् ददर्शात्मनि भूतेषु तमेवावस्थितं विभुम् तमेवं शीलसम्पन्नं ब्रह्मण्यं दीनवत्सलं गुप्तारं धर्मसेतूनां मिलिरे पितरं प्रजा षट्त्रिंशत्वर्षसहस्रं शशास कृतिमण्डलं भोगैः पुण्यक्षयं कुर्वन् अभोगैरशुभक्षयम् एवं बहुशवं कालं महात्मा विचलेन्द्रिय त्रिवर्गौपैकं नीत्वा पुत्रायादानुपासनम् मन्यमान इदं विश्वं मायारचितात्मनि अविद्यारचितस्वप्न गन्धर्वनगरोपमम् मत्स्यपत्यसुहृदो बलवृद्धं कोशम् अन्तःपुरं पुरीविहार भुवश्च रम्या भूमण्डलं जलधिमे कलमाकलज्य कालोपसृष्टमिति स प्रजजो विशालाम् तस्यां विशुद्धकरणशिववार्पिगाय बद्ध्वासनं जितं मनुरुन्मसावृताख्य स्थूले दधार भगवत् प्रतिरूपयेतत् ध्यायंस्तदद्य भवतु विसृज्य तत्समादौ भक्तिं हरौ भगवती प्रवहन्नजस्र आनन्दबाष्पकलया मुहुरर्जमान विक्लिद्यमान हृदय पुलकाचिताङ्गो नात्मानमस्मरतसा भीतिमुक्तलिङ्ग स ददर्श विमानाग्र्यं नभसोऽवतरद्ध्रुवः बिभ्राजयद्दश दिशो राकापतिमिवोदितम् तत्रानु देवप्रवरौ चतुर्भुजौ श्यामौ किशोरावरुणम्बुजे कृणौ स्थितावष्टभ्य गदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ विज्ञाय तावत्तम् अगाय किङ्करा बभ्युत्थितसाध्वस विस्मृतक्रमः न नाम नामानि गुणन्मधुद्विषः पार्षत्प्रधानाभितिसहितां सङ्गताञ्जलि तं कृष्णपादाभिनिविष्टचेतसं बद्धाञ्जलिप्रश्रयनमग्रयनम्रकन्धरं सुनन्दनन्दावुपस्कृत्य सस्मितं प्रत्युत चतुः पुष्करनावसम्मतो सुनन्दनन्दावुचतुः भो भो राजन् सुभद्रं ते वाचं नो अवहितः जः पञ्चवर्षतपसा भवान् देवं अतीतृपत् तस्याखिलजगद्धातुरावां देवस्य साङ्गिणः पार्षदाभ्यसम्प्राप्तो नेतुं त्वं भगवत्पदम् सुदुर्जयं विष्णुपदं जितं त्वया जत्सुरयो प्राप्य विचक्षते परम् आतिष्ठ तच्चन्द्रदिवाकरादयो ग्रहर्घ्यताराः परिजन्ति दक्षिणम् अनास्थितं ते पितृभिरन्यैरप्यङ्गकरेचित् आतिष्ठ जगतां वन्द्यं तद्विष्णो परमं पदम् एतद्विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितमायुष्मन् अधिरोढुं त्वमर्षि मैत्रेयोवाच निशम्य वैकुण्ठ निजोज्य मुख्ययो मधुच्युतं वाचं गुरुक्रमप्रियः
कृताभिषेक कृतनित्यमङ्गलो मुनिन् प्रणम्याशिषमम् अभ्यपादयत्। परित्याभ्यर्थदृष्ट्याज्ञं पार्षदात् अभिवन्द्य च ईयेष ततधिष्ठातुं बिभ्रद्रूपं हिरण्मय। तदोत्तानपदः पुत्रो ददर्शन्तकमागतं मृत्युर्मूर्ध्नि पदं दत्त्वा आरुरोहाद्भुतं गृहम्। तदा दुन्दुभयो नेदुर्मृदङ्गपणवादयः गन्धर्वमुख्याः प्रजगुः पेतुः कुसुमवृष्टयः। स च स्वर्लोकमारोक्यन् सुनीतिं जननीं ध्रुवः अन्यस्मरदगं हित्वा दीनां दास्यो त्रिविष्टपम्। इति व्यवसितं तस्या व्यवसाय सुरोत्तमौ दर्शयामास दुर्देवीं पुरोजानेन गच्छतिम्। तत्र तत्र प्रशंसद्भिः पथि वैमानिकैः सुरैः अवकीर्यमाणो ददृशे कुसुमै क्रमशो गृहान्। त्रिलोकीं देवजानेन श्रोतिव्रज्य मुनिनपि परस्तात् जध्रुवगतिर्विष्णुः पदं मताभ्यगात्। जद्भ्राजमानं सुरुचैव सर्वतो लोकास्त्रय ह्यनुविभ्राजन्त एते। जन्नाव्रजन्तु सुजैनुनुग्रहा व्रजन्ति भद्राणि चरन्ति ये निशम्। शान्ताः समदृशः शुद्धा सर्वभूतानुरञ्जना जान्तन्यसाच्युतपदम् अच्युतप्रियबान्धवा। इत्युत्थानपदः पुत्रो ध्रुवः कृष्णपरायणः अभूत्रयाणां लोकानां चूडामणिरिवामूलम्। गम्भीरवेगोन्मिषं ज्योतिषां चक्रमाहितं यस्मिन् भ्रमति कौरव्य मेढ्यामिव गवां गणः। महिमानं विलोक्यस्य नारदो भगवान् ऋषि आतुद्यं वितुद्यं च श्लोकान् सत्रे गायत्प्रचेतसाम्। नारद उवाच नूनं सुनीते पतिदेवताया तपः प्रभावस्य सुतस्य तां गतिं दृष्टाभ्युपायानपि वेदवादिनो नैवाधिगन्तुं प्रभवन्ति किं नृपाः। यः पञ्चवर्षो गुरुदारवाक्शरैर्भिन्नेन जातो हृदयेन दूयता वनं मदादेश करोजितं प्रभु जिगाय तद्भक्तगुणैः पराजितम्। जक्षत्रबन्धुर्भुवि तस्याधिरूढम् अन्वारुरुक्केदपि वर्षपूगैः षट्पञ्चवर्षो जदो विरल्पैः प्रसाद्य वैकुण्ठम् अवाप तत्पदम्। मैत्रेय उवाच एतत्ते अभिहितं सर्वं यत्पृष्टो अहं ह्यः त्वया ध्रुवस्य दामजसश्च चरितं सम्मतं सताम्। धन्यं यशस्यम् आयुष्यं पुण्यं स्वस्थयनं महत् स्वर्गं द्रव्यं सौमनस्यं प्रशस्त्यम् अघमर्षणम्। श्रुत्वैतश्रद्धया भीक्ष्मम् अच्युतप्रियचेष्टितं भवेत् भक्तिर्भगवती जया स्यात् क्लेशसङ्कया। महत्त्वम् इच्छतां तीर्थं श्रोतुः शिलादयो गुणाः यत्र तेजस्तदित्सूनां मानो यत्र मनस्विनां। प्रजतः कीर्तयेत् प्रातः समवाये द्विजन्मनां सायं च पुण्यश्लोकस्य ध्रुवस्य चरितं महत्। पौर्णमास्यां शनिबाल्यां द्वादश्यां श्रवणे अथवा दिनक्षये व्यतिपाते सङ्क्रमिर्कदिनेऽपि वा। श्रावयेत् श्रद्धदानानां तीर्थपादपदाश्रय नेच्छं तत्त्वात्मनात्मानं सन्तुष्ट इति सिद्ध्यति। ज्ञानम् अज्ञाततत्त्वाय जो दद्यात् सत्पथे मृतं कृपालुर्दिननाथस्य देवास्तस्यानुगृह्णते।
इदं मया ते अभिहितं कुरुध्वः ध्रुवस्य विख्यातविशुद्धकर्मणः हित्वार्भकः शरणकानि मातुर्गृहं च विष्णुं शरणं यो जगाम। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवचरितं नाम द्वादशोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेः अपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।